रामप्रणमस्तोत्रम्। विश्वेशमादित्यसमप्रकाशं पृषत्कचापे करयोर्धनदानं सदा हि साकेतपुरप्रपीद मानन्दवर्धं प्रणमामि रामं नानागुणैर्भूषितमादिदेवं दिव्यस्वरूपं विमलं मनोज्ञम् आपत्सुरक्षाकरमीशचाप भृङ्गं सुसङ्गं प्रणमामि रामं सीतापतिं सर्वनतं विनीतं सर्वस्वदातारमनन्तकीर्तिं सिद्धैः सुयुक्तं सुरसिद्विधान कर्तारमीशं प्रणमामि रामं शुभप्रदं दाशरथं स्वयंभुं दशास्य हन्तारमुं सुरेड्यं कटाक्षदृष्ट्या करुणार्धवृष्टि प्रवर्षणं तं प्रणमामि रामं मुदाकरं मोदविधानहेतुं दुःस्वप्नदाहीकरधूमकेतुं विश्वप्रियं विश्वविदूतवन्द पदाम्बुजं तं प्रणमामि रामं रामस्य पाठं सततं स्तुतेर्यः करोति भूतिं करुणासुराम्यं प्राप्नोति सिद्धिं विमलां च कीर्ति मायुर्धनं वंशबले गुणं च।